रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापं भुक्तिं मुक्तिं च च विन्दति। विन्दति। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय रघुनाथाय नाथाय नाथाय सीताय सीताया पतये पतये नमः। नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयी स्फटिकमणिमयीम् अक्षमालान् दधाना हस्तेनैकेन पद्मम् सितमपि च शुकम् पुस्तकम् चापरेण भासा कुन्देन्दुशङ्खः स्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयम् निवसतु वदने सर्वदा सुप्रसन्ना। मूकं करोति वाचालं पङ्गुं पङ्गुं लङ्घयते लङ्घयते गिरिम् गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमानन्दमाधवम्। शान्ताकारं भुजगशयनं भुजगशयनं पद्मनाभं सुरेशम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। इति ध्यानं कृत्वा इदानीं वयं अद्य श्वः नूतनानि श्लोकानि पश्यामः। अद्य केवलं पारायणमेव कुर्मः। भवान् करोति वा? कर्तुमिच्छति वा? करोतु तर्हि। साक्षात् 25 तः करोतु। भवान् वदति It will take little bit less time, so you start from here. full till 100. No. I'll tell you. And then if it is only 50, I can do from the beginning. Okay. एषः मम मित्रः सुदर्शनः नमस्कारः। संस्कृतं पाठयति। नमस्कारः। सौभाग्यं मम अत्र भवितुम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधन्नरम् श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकेर्नारदो वचः श्रूयतामिति चामन्त्र्यप्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतान्नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्तुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमः श्रीमान् धाता रिपुनिषूदनः रक्षिता रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्
सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुमैच्छत् प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी पूर्वं दत्तवरा देवी वरमेन मयाचत विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनाद् राजा धर्मभाषेण संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरः प्रतिज्ञाम् अनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया देवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणा वनेत्रयः देवगन्धर्वसङ्काशास्तत्र ते न्यवसन् सुखम् चित्रकूटं गते रामे पुत्रशोकातुरस्तथा राजा दशरथः स्वर्गं जगाम विलपन् सुतम् मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः स जगामवनं वीरो रामपादप्रसादकः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं राममार्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशाद् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव रामपादावनुस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः प्रविश्य तु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राह इन्द्रं शरासनं खड्गं च परमप्रीतस्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् स तेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थान निवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान्
क्षरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसिता जनस्था निवसता वने क्षम्यताम् निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्च्छितः सहायं वरयामास मारीचन्नाम राक्षसम् वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यम् रावणः कालचोदितः जगाम सह मारीचस्तस्याश्रमपदं तदा तेन मायाविना दूरमपवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीम् राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः प्रबन्धन् नाम रूपेण विकृतं घोरदर्शनम् तन्निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवम् सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यग् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेण हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः धन्यवादः अस्तु so that is the aim eventually one day Yeah, long. It's a long way. is somebody else ready to do parayana? Yes, sir. Okay, ma'am. Would you like to start from 25 because we are already at almost 60? Sure, sir, but the last 5 to 6 slokas, I'll I'm help not you. that confident. Okay, sure, I'll do it. Bhrataram Daito from there, right? Yes, ma'am. Or you can Yes. start from 24 actually. Okay. स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं Kaikeyya व्रजन् Priyakarana. कैकेय्या okay. Kaikeyya Priyakaranaat. Okay. पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्न स्नेहाद्विनयसम्पन्न Nakara. It's not Okay. ra. Yeah. Okay. स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् Saubhratra. Bhakarah. Okay. Saubhratra. Okay. भ्रातरं दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणीत् यथा ओके पौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गिबेरुपर can you please help me with the Shringibera Sutan Ganga Kule Vyasarjayat. okay शृङ्गिबेरपुरे सूतं गङ्गाकुले व्यसर्जयत् Ganga Kule. okay
शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत्. So Kula, not Kula. Kula means chancellor or family, etc. But Kula is Kulai. Kulai Kula. Kula इत्युक्ते or Kula. Yes. Near the pond or pool, etc. Okay. Bank iti. Kulam. Ganga Kule ityukte at the bank of Ganga. Okay. Okay. Kula does not make sense. Kula. Okay. Okay. शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत्. गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम्. गुहेन सहितो रामो लक्ष्मणेन च सीतया. तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकः. चित्रकूटमनुप्राप्य Udakaha. दकाः. तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः. Nadistirnatva. That this There should is be a heard. okay. I will repeat that again. गुहेन सहितो रामो लक्ष्मणेन च सीतया. तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः. चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात्. रम्यमावासथं कृत्वा रममाणा वने त्रयः. Ramyam avasatham krutva. Ramyamavasatham krutva. Okay. रम्यमावसथं कृत्वा रममाणा वने त्रयः. देवगन्धर्वसङ्काशास्तत्र तेऽन्यद्वसुखम्. Okay. Tatra संसुखम्. te nyavasan sukham. Okay. देवगन्धर्वसङ्काशास्तत्र तेऽन्यवसन् सुखम्. चित्रकूटं गते रामे पुत्रशोकातुरस्तथा. राजा दशरथः स्वर्गं जगामविलपन् सुतम्. मृते तु You तस्मिन्. are sometimes missing the Mahapranas man. Okay. You are calling this ta, etc. So just Okay. slightly more mindful. Okay. Raja राजा. Dasharathaswargam. Okay. राजा दशरथः स्वर्गं Tha, जगामविलपन् सुतम्. not ta, tha. Hmm. You Tha. can you see the difference? It's not tak tavattu. It's tha, Okay. Tha. Dirgha tha. right? Yeah. Dasharatha, not Dasharatha. Hmm. Hopefully the difference is slightly more Yes. clearer. Dasharathah. Okay. Thaha, yes. Yes. Dasharathaswargam jagama Okay. vilapansutam. You are Raj. almost there. Like you are 99% correct. Just Okay. don't worry Okay. No about it. problem. I Yeah. got it. राजा दशरथः स्वर्गं जगामविलपन् सुतम्. मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्ध्वजैः. Vasishtha वसिष्ठ. pramukhair both Okay. Mahapranas you are missing. वसिष्ठप्रमुखैर्द्विजैः. Pramukhai. Okay. मृते तु तस्मिन् भरतो वसिष्ठः प्रमुखैर्द्विजैः. No, something is amiss. Can you try again? This part. वसिष्ठः. Okay. वसिष्ठः प्रमुखैर्द्विजैः. You are saying ha. Like there is no Okay. visarga or hakara there. Vasishtha pramukhair dvijaihi. Vasishtha pramukhair dvijaihi. Okay. वसिष्ठः प्रमुखैर्द्विजैः. Okay. वसिष्ठः प्रमुखैर्द्विजैः. Can you say tha? Tha. Kha. Tha. Yes. Ah. Kha. Kha. Okay. Okay. We put more force. Slightly more. Okay.
वसिष्ठप्रमुखैर्द्विजैः. Ah. So Okay. normally, because this is a Vattakshara, it is a Samyuktakshara, you give a Hmm. little bit more. Vasishtha Pramukhair Dvijaihi. You see that What? Vasishtha Pramukhai is correct only. There is a Hmm. slight gap where you are giving more stress on that pa. Like, of course, these are very, very minute things. There is no need to Okay. change anything, but yeah, still. Okay. I am just It's fine tuning. Yes, वसिष्ठ I got it. प्रमुखैर्द्विजैः. Okay. Okay. वसिष्ठप्रमुखैर्द्विजैः. Good enough. Okay. नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः. Again, नैच्छद्राज्यं महाबलः. स जगाम वनं वीरो रामपादप्रसादकः. गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम्. अयाचद्भ्रातरं राममार्यभावपुरस्कृतः. very good. त्वमेव राजा धर्मज्ञ त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत्. रामोऽपि परमोदारः सुमुखः सुमहायशाः. सुमुखः न सुमुखः. Yes, okay. रामोऽपि परमोदारः सुमुखः सुमहायशाः. मया हाँ. Okay. न चैच्छप्रियरादेशाद्राज्यं. चैच्छत् पितुरादेशात्. Can you repeat it, न please? चैच्छत् पितुरादेशात्. You said something Okay. else instead of Okay. पितुरादेश. Okay. न चैच्छत् पितुरादेशाद्राज्यं रामो महाबलः. पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः. पुनः पुनः. ओके. पुनः निवर्तयामास ततो भरतं भरताग्रजः. सकाममनवाप्यैव रामपादावुपस्पृशन्. Yes. नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया. गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः. रामस्तु पुनरालक्ष्य नागरस्य जनस्य च. तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः. One second. Others who Yes. are muted, they can also follow all of this and they can also try to say it along with her, so that it is also a practice for you. Don't sit idle. Yeah. All right. Yes, ma'am. Please Yes. continue. Sorry for that. No problem. I finished that. प्रविश्यतु महारण्यं रामो राजीवलोचनः. विराधं राक्षसं हत्वा शरभङ्गं ददर्शः. सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा. अगस्त्यवचनाच्छैव जग्रा This is not जग Mahaprana. Yeah. Oh yes. Yes. Okay. I got confused. अगस्त्यवचनाच्चैव जग्राहेन्द्रं शरासनम्. Okay. खड्गं च परमप्रीतस्तूणी चाक्षयसायकौ. अक्षयसायकौ. Okay. खड्गं च परमप्रीतस्तूणी चाक्षयसायकौ. वसतस्तस्य रामस्य वने वनचरैः सह. ऋषयोऽभ्यागमन् सर्वे Okay. वधायासुररक्षसाम्. Okay. ऋषयोऽभ्यागमन् सर्वे वधायासुरराक्षसाम्. रक्षसाम्.
Okay, sorry about that. ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् स तेषां can you help me with that? सतेषां प्रतिशुश्राव प्रतिशुश्राव स तेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधः सम्यति रक्षसाम् ऋषीणां continue ऋषीणामग्निकल्पानां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां very nice तेन तत्रैव वसता निवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखान् वाक्यादुद्युक्तान् उद्युक्तान् सर्वराक्षसान् उद्युक्तान् वाक्यात् उद्युक्तान् ओके वाक्यादुद्युक्तान् ओके ततः वाक्यात् उद्युक्ता you can break it ओके ओके ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् पुनः खर शूर्पणखा ओके ततः शूर्पणखा वाक्यादुद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसम् निजघानरणे रामस्तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनाम् रक्षसां निहतान्यासन् निहतान्यासन् कति सहस्राणि 14 ओके रक्षसां निहतान्यासान् सहस्राणि 14 ततो निहतान्यासान् इति न निहतानि आसन् ओके आसन् you know right yes not आसन् asana asan not asan asan how do I get ne asan is the past tense astistah santi आसीदास्ताम् आसन् yes okay आसीत् आस्ताम् आसन् the past tense of asti is आसीत् आसन् is past tense of santi yes okay past tense of santi आसन् okay रक्षसां निहतान् आसन् सर्वस्त्राणि 14 सहस्राणि 14 I'm so sorry about that. no Okay, don't need to say sorry okay. it's okay सहस्राणि 14 ततो सहस्राणि इति न सहस्राणि okay there is no सहस्राणि सहस्राणि 14 no this is a common problem like this is a mistake I have heard that this is very common amongst many people where wherever they see sra they instead of saying it as sra they say it stra which is incorrect so we should always say sra सहस्राणि 14 okay रक्षसां निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं Marichan nama rakshasam. So if you do sandhi, so that is Marichan. also possible. No. What you said is correct only. Okay. It's not wrong. This increasing the horizons. If you Sure. Sahayam varayamasa marichan nama rakshasam Varyamanas bahusho marichena saravanaha. So one more thing,
because Okay. this anuswara is followed by vakara. Sahayam, sahayam varayamasa. So that Okay. would be also possible. Okay. So sahayam. Sahayam. No, it's okay. I'm just letting you know. That's all. No problem. Ah, Sahayam varayamasa marichannaam rakshasam. sahayam, sahayam varayamasa. Okay, yav. Okay. Okay. Yes. Yav. Sahayavvarayamasa marichannaam rakshasam. Yav. Varyama. No. There is no vak bhavatu. It's not there. Okay. There is no samyukta akshara. Yav. It should be Yeah. nasal. Sahayam varayamasa iti. Okay. Sahayam We varayamasa. are saying sahayam. Sahayam na. Sa. Sahayam varayamasa. Okay. The lips should, Okay. should not touch. There should Okay. be a gap. Sahayam varayamasa. Like, why Okay. am I saying this is, without anything, just the anuswara itself makes that kind of sound. So Yeah. whenever you have this is actually that is Okay. the sound it should make. But because of whatever is following it, depending on what is following it, it takes that thing's shape. If it is Okay. fa, it takes nga, it becomes nga, right? Okay. Etc. But Okay. on Okay. its own, it should make something like va with anuswar, like something like this. Oh. Okay. Okay. Oh. Yeah. Okay. Okay. It's just an interesting fact. Okay. Okay. But yeah, that's why, like, even when you listen to some of these Veda mantras, you'll find Okay. this sound, Okay. right? You might wonder why it is there. I'm just letting you know. Okay. Yeah. Okay. Sahayam, Okay. sahayam. Sahayam Ah, varayamasa marichannaam rakshasam. very nice. Varyamana. Okay. You got it. Varyamana. Okay. Just No a problem. second. Let me share this with Okay. you. Can you see it? Yes. Okay. Yes. We can. Varyamana subahusho मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः काललोचन कालचोदितः ओके ओके Choditaha. ओके ओके अनादृत्य तु तद्वाक्यं रावणः कालचोदितः Ravana Kalacho Ravana Ah, Kalachoditaha. You right. can exaggerate that sound a little bit more. Yeah, but Okay. that's all right. Jagamasah marichastas. Sir, can you help me with this स verse? जगामसः मारीचः Tasya. तस्याश्रमपदं तदा अथवा Okay. जगामसः मारीचस्तस्याश्रमपदं तदा Okay. Jagamasah marichastasyaashramapadaं tada तेन मायाविना दूरमपवाह्य नृपात्मजौ. Is दूरम् this अपवाह्य. okay? दूरमपवाह्य. Okay. Yes. तेन मायाविना दूरमपवाह्य नृपात्मजौ जहार भार्यां रामस्य. Can you scroll a little bit Oh, down? sorry. No problem, no problem. I just got it. जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम्. ब्रह्मत्वा जटायुषम्. जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम्. गृध्रं च निहतं दृष्ट्वा श्रुतां गृध्रं श्रुत्वा च मैथिलीम्. गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीम्. राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः. राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः. राघवः ओके राघवः शोकसन्तप्तो
विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रन् दग्ध्वा जटायुषम् ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमाणो मार्गमाणो वने सीताम् राक्षसम् सन्ददर्शः मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धन्नाम रूपेण विकृतम् घोरदर्शनम् कबन्धन्नाम रूपेण विकृतं घोरदर्शनम् तम् निहत्य महाबाहुर्ददाह स्वर्गतश्च सः तं निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीम् धर्मचारिणीम् सहाय स स चास्य चास्य कथयामास शबरीं धर्मचारिणीम् श्रमणीम् धर्मनिपुणाम् अभिगच्छेति राघवम् श्रमणीं धर्मनिपुणामभिगच्छेति राघवम् अभिगच्छेति राघवम् Okay. अभिगच्छेति राघवम् सोऽभ्यगच्छन्महातेजाः शबरीम् शत्रुसूदनः सोऽभ्यगच्छन् महातेजा शबरीं शत्रुसूदनः Here, if you want to do sandhi, सोऽभ्यगच्छन् महातेजाः शबरीम्. So that is how it should sound. It should not be सोऽभ्यगच्छन् महातेजा शबरीम्. No, that visarga has turned into a half sha. So Okay. Yes. it should be heard. सोऽभ्यगच्छान् महातेजाः शबरीं शत्रुसूदनः सोऽभ्यगच्छान् इति उक्तवती सोऽभ्यगच्छन्. I'm sorry. Okay. सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः हनुमद्वचनाच्छैव सुग्रीवेण समागतः चैव इति न चैव. चैव ओके Ah, so हनुमद्वचनाच्चैव सुग्रीवेण समागतः अद्भुतं बहु सम्यक् पठितवती भवती धन्यवादः सुन्दरमासीत् धन्यवादाः. धन्यवादः इदानीं कः पठितुम् इच्छति? me sir Yes ma'am, you can start. From 24. Sajagama. That is Yes. 24, no? Yes. सजगाम वनं वीरः प्रतिज्ञान् अनुपालयन् पितुर्वचन निर्देशात् कैकेय्याः प्रियकारणात् तं पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् अथवा कैकेय्याः प्रियकारणात्. Just give a gap if you don't want to do sandhi. That is also fine. Okay. Yes ma'am. पितुर्वचन निर्देशात् वचन हाँ जी. पितुर्वचन निर्देशात् कैकेय्याः प्रियकारणात् कैकेय्याः हाँ जी. कैकेय्याः प्रियकारणात् दीर्घ हाँ जी. याः थोड़ा और लंबा होगा.
हम्म, कैकेय्याः प्रियकारणात्। कैकेय्याः प्रियकारणात् बस इतना ही, बहुत बढ़िया। तं व्रजन्तं प्रियो भ्राता लक्ष्मणो नुचुगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातुः और भ्रातुः। भ्रातुः ओके भ्रातरं दयितो भ्रातुः सौभ्रातृम् अनुदर्शयन् सौभ्रात्रम्। भ्रात्रम् ओके भ्रातृ हाँ भ्रातरं दयितो भ्रातुः सौभ्रात्रम् अनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारी नामुत्तमा वधूः वधूः हाँ दीर्घ है, देखिए। वधूः सर्वलक्षणसम्पन्ना नारी नामुत्तमा वधूः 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 उत्तमा, देखिए ये उत्तमा है, उत्तमा नहीं, उत्तमा। उत्तमा उत्तमा हाँ जी, थोड़ा उत्तम उत्तमा वधूः। उत्तमा वधूः नारी न उत्तमा वधूः नारीणाम उत्तमा वधूः। नारीणाम, नारीणाम् नारीणाम ओके का मतलब होता है नारियों में, में हाँ सारे नारियों में यस उत्तमा वधूः। शी इज ना ग्रेटेस्ट, उत्तमा। नारीणाम् उत्तमा वधूः हाँ जी, बस इतना ही। सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरीर्नुगतो दूरं पित्रा दशरथेन च दशरथेन च दशरथेन च शृङ्गबेरपुरे सूतं शृङ्गिबेरपुरे शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः बहुदकाः बहूदकाः बहुदकाः दा दा दा। बहूदकाः हाँ जी, नदीस्तीर्त्वा बहूदकाः बहुदकाः। अब आधा कर रही हो, बहुदकाः इति बोल रही हो। ओके बहुदकाः। बहूदकाः हाँ जी, बहूदकाः ओके बहूदकाः हाँ। चित्रकूट अनुप्राप्य चित्रकूटम् अनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथम् ओके रम्यमावसथम् only or something हाँ else जी, बस रम्यम ओके आवसथम, रम्यमावसथम कृत्वा, रम्य बस ये वही है, सही पढ़ रही हो आप। ओके रम्यमावसथं कृत्वा रममाणवने त्रयः रममाणा वने त्रयः। रममाणवने रममाणवने त्रयः देवगन्धर्वसङ्कासः तत्र संकाशाः संकाशाः। ओके देवगन्धर्वसङ्काशाः तत्र ते नवं सुखं तत्र ते न्यवसन् सुखम्। तत्र ते न ओके से अगेन न्यवसन् सुखं न्यवसन् सुखं हाँ न्यवसन् सुखम्। न्यवसन् सुखं तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा
राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतो वसिष्ठ प्रमुखैर्द्विजः द्विजैः वसिष्ठ प्रमुखैर्द्विजैः। हाँ, आप द्विजैः पूछ रही थी ना कहा है ये, पहले नहीं देखा है। हाँ अभी प्रमुखैः द्विजैः, प्रमुखैः द्विजैः, प्रमुखैर्द्विजैः। आप देख रही हो? हाँ हाँ, तो प्रमुखैः, उसके बाद द्विजैः, ये है। तो संधि की वजह से क्या हो रहा है, ये जो विसर्ग है ना, ऊपर ये बन रहा है। तो इसकी प्रमुख वजह से वसिष्ठ प्रमुखैर्द्विजैः, ऐसे। वसिष्ठ प्रमुखैर्द्विजैः प्रमुखैर्द्विजैः। ओके प्रमुखैर् हाँ जी, प्रमुखैर्द्विजैः बस। प्रमुखैर्द्विजैः वसिष्ठ प्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः युज्यमानो राज्याय नैच्छत् राज्यं महाबलः। नियुज्य नियुज्य, नियुज्य, नियुज्य नहीं। आप ओके आधा मत कीजिए नकार को, पहला वाला नियुज्य। नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः राज्याय नहीं, राज्याय। राज्याय ओके आई एड इट ना आई एम एडिंग इट आई गेस हाँ हाँ, आप बाद में करेक्ट बोल रही हो आप। राज्याय हाँ जी, बस। नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः सजगाम वनं वीरो रामपादप्रसादकः रामपादप्रसादकः। ओके रामपादप्रसादकः दकः, दकः इति मास्तु, दकः प्रसादकः प्रसादकः। प्रसादकः बस, प्रसाद थोड़ा आपके लिए बहुत प्रसाद हार्ड है। आई कैन अंडरस्टैंड। and yeah it's like unconsciously I am missing it हाँ हाँ हाँ, वो वही तो बहुत हार्ड है ना। जब पता हाँ लगता है कि हाँ इधर मिस्टेक हो रहा है तो करेक्ट भी कर सकते हैं। जब वो yeah अनकॉन्शियसली हो जाता है, लगता भी नहीं हमने गलती किया है। yes हाँ, कोई बात नहीं, प्रसाद आपको आ जाएगा, इतना चिंता मत कीजिए, आ जाएगा। जी ओके गत्वा तु सुमहान okay I think I'm kind of forgetting everything इट्स ओके okay मैम, डोंट वरी, इट्स ओके, इट्स ओके, टेक इट इजी। गत yeah गत्वा तु सुमहानात्मान् रामं सुमहात्मानं, सुमहात्मानं गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रात्रं रामो भ्रातरम्, अयाचत् भ्रातरं रामम् आर्य अयाचत् भ्रातरम्, भ्रा भ्रातरम्। अयाचद् भ्रातरं रामम् आर्यभाव उपस्कृतः उपस्कृतः, आर्यभाव पुरस्कृतः, आर्यभाव पुरस्कृतः। ओके अयाचद् भ्रातरं रामम् आर्यभाव पुरस्कृतः कृतः हाँ जी, बस उतना ही। त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत्
Ramopi Parmodarah. Paramoda. Sana, here it will. क्या? After that, Parmodarasa or Raha. रामोऽपि परमो दारः सुमुखः सुमहायशाः। अगर संधि करना चाहती है तो वैसे बनेगा, नहीं तो हाँ. रामोऽपि परमो दारः सुमुखः सुमहायशाः, I ऐसे think I बनेगा। will break only first. हाँ. Ramopi Parmodarah. परमोदारः Parmodarah. Okay. अब इसको Ramopi आधा कर Par. रही हो आप, इसको आधा हाँ. कर रही हो, इसको I भी आधा कर रही हो, आराम से। रामोऽपि परमोदारः सुमुखः सुमहायशाः सब बढ़िया। न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्त्यमास ततो भरताग्रजः. I think I break the flow. I just did something else. निवर्तयामास ततो भरतं भरताग्रजः। निवर्त्य निवर्त्यमास निवर्तयामास निवर्तयामास ततो भरतं भरताग्रजः बस नहीं। सकाम सकमा सकामं सकामं सका सकामं सकामम् अनवाप्यैव सकामम् अनवाप्यैव रामपाद उपस्पृशन् रामपादावुपस्पृशन् रामपादावुपस्पृशन् रामपादा उपस्पृशन् वो रामपादावुपस्पृशन्। हाँ जी, उपस्पृशन् हाँ जी। उपस्पृशन् हाँ. रामपादौ उपस्पृशन्, padau upasprishan, when it becomes a sandhi, this au becomes av. So what is happening is, in this sandhi, you have the following combination. So what is happening is, let me make it bigger. No. Au followed by u. So what is happening is, because of this u, this au becomes av. And then anyways, the u is unchanged. Because of that, it becomes avupasprishan. Avu. Avupas. Okay, avupas. Avupas. Ramapadavupasprushan. रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया बहुत बढ़िया। गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च. I think I missed Ra again. रामस्तु पुनरालक्ष्य नागरस्य जनस्य च. नागरस्य जनस्य च. Okay. तत्रागमनमेकाग्रो दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः। ठीक है। प्रविश्य तु महारण्यं रामो राजीवलोचनः विराधन् राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं
च अगस्त्य भ्रातरं तथा सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा बस नहीं अगस्त्यवचना चैव जगा वचनाचैव इसको आधा मत कीजिए ओके अगस्त्यवचना चैव जग्राहेन्द्रं शरा हैन्द्रम है जग्राहैन्द्रम जग्राहेन्द्रं शरासनं खड्गन ओनली ना खड्गं च यस हाँ खड्गं च परम प्रीतः परमप्रीतः खड्गं च परमप्रीतः तूणी चाक्ष्य सायको पूर्णी चाक्षयसायकौ तूणी चाक्षय सायको हाँ बस औ होना चाहिए ओ नहीं कौ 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 तूणी चाक्षय सायकौ वसतः तस्य रामस्य वने वनचरे वसतस्तस्य वसतस्तस्य it's actually vasatah tasya on sandhi it became vasatastस्य वसतस्तस्य रामस्य वने वनचरैः सह चरैः सह वने वनचरैः सह वने वनचरैः सह मतलब इधर संधि होगा तो वनचरैः सह वनचरैः सह बस वनचरैः सह I think I will take a break now. इधर हम लोग देंगे it's already 8 o'clock. I do not want to take more of your time. Chandan ji and Mahesh ji, you could not get a chance today. Definitely tomorrow, if possible, we will do it. Oh, definitely no problem, sir. We were reciting as you were saying it. It is learning anyway. Okay, sir. Thank you very much. Chandan ji, you are about to say something. Yes, sir. Yes, definitely, sir. धन्यवादाः नमस्काराः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा anything you are saying something? When will be tomorrow class? I was thinking, let's see. I don't know because people are not coming at 10:30. Oh, sorry, 9:30, not 10:30. We'll see. Yeah. Whenever Okay. other people are coming, that time we'll have class. Most probably 7 only. Okay. One thing also I want to ask you. Yes, ma'am. Can you recite